नमो नमः। ज्ञानम् अनन्तं वर्तते। मनुष्यः पठति, स्त्री पठति, पठनस्य समाप्तिः न भवति। अतः पठनम् अधिकृत्य कदापि गर्वः न करणीयः। भवद्भिः दृष्टमेव यदा अस्माकं भूतपूर्व प्रधानमन्त्रिणा एकेन भूतपूर्वेण राष्ट्रपतिमहोदयैः सह वार्तालापं करोति स्म, अथवा भूतपूर्व प्रधानमन्त्रीमहोदयः वार्तालापं कुर्वन्ति स्म, तदा उभयोः एव अविवाहितौ तेषां लक्ष्यम् आसीत्, तयोः वा लक्ष्यम् आसीत् देशस्य कल्याणं। तदा संहत्यर्थं, प्रतिष्ठार्थं, सुरक्षार्थं वार्तालापः अभवत्, यत् न एव चिन्तितं परन्तु कार्येण कृतमस्ति, यस्य फलं वयं भारतीयाः उपभोगं कुर्मः। अधुना अस्माकं देशः न तु न्यूनः उपरि वर्तते सुरक्षा प्रसङ्गे। अस्तु, अस्माभिः कदापि गर्वः न करणीयः। आत्मनः प्रतिष्ठां एव चिन्तयित्वा पुनः पुनः प्रतिष्ठाः प्राप्स्यन्ते। अतः प्रतिष्ठां ग्रहणं कृत्वा कदापि गर्वः न करणीयः। यथा एव भवद्विदिष्टमेव रोहितः जले तिष्ठति, न तु एव बहु विशालः वर्तते अन्येषां इव, किन्तु जले न तु एव शब्दं करोति। यः गुणवान् वर्तते सः तादृशं शब्दं न करोति, गर्वं न करोति, अहङ्कारं न प्रदर्शयति। अस्तु एव समाजकल्याणाय एव गर्वः नाशयति। महद्भ्यः जनेभ्यः अस्माभिः शिक्षा प्रापणीया। अस्तु, नमो नमः।